विद्वान् प्रतिशश्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूत पृथिव्यैरसाः च विश्वकर्मणः समवर्तताभि तस्य त्वष्टा विदधूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीर